జనాలు కనపడద్దు అయ్యప్ప అటు చాలు రమేష్ పూలు ఒళ్ళో తీసుకో పూలు హవి అయ్యప్ప పూజ ఇప్పుడు అందరూ శ్రద్ధతోటి అందరివి అయిపోయి అష్టోత్తరాలు అవిను ఒక్కొక్క పువ్వు పాదాల దగ్గర శరణమై पूजामि कर्णौ पूजामि अतिदीक्षान दत्तान पूजामि पाप विनाशनं ललाट पूजामि शत्रुनाशनं नासिकां पूजामि पुत्रलाभं चिबुकं पूजामि गजाधिपं औष्ठव पूजामि गणेश पूजामि गजान पूजामि चिद्रूपान् शिरः पूजामि सर्वशक्तिधरान् सर्वाणि अंगानि पूजयामि स्वामी हरिहरपुत्र सहस्रनाम स्तोत्र महामंत्रस्य अर्धनारीश्वर ऋषिः अनुष्ठुप्छन्दः देवता राम बीजं ह्रीं शक्तिः ह्रूं कीलकं श्री हरिहरपुत्र प्रसाद सिद्ध्यते सहस्रनाम जपे विनियोगः राम अंगुष्ठाभ्यां नमः ह्रीं तज्जनेभ्यां नमः ह्रूं मध्यमाभ्यां नमः ह्रीं मनामिकाभ्यां नमः ह्रूं गरिष्ठिकाभ्यां नमः नक्करदलकरपृष्ठाभ्यां नमः राम दयाय नमः ह्रीं शिरसे स्वाहा ह्रूं शिखाय वषटो ह्रीं कवचाय हुं ह्रौं नेत्रत्रयाय वषटो नः अस्त्राय फट् भूर्भुवस्वरों इति दिग्बन्धः ध्यानं ध्यायेत् उमापति रमापति भाग्यपुत्रं नेत्रोज्ज्वलं करतलं भस्ताभिरामं विश्वेकवश्यमृगाविनोदं वाञ्छाररूपोरदं वरभूतनाथं लं पृथ्वी दत्तात्मने हरिहरपुत्रय्यप्प स्वामिने नमः गन्धं परिकल्पयामि लं पृथ्वी दत्तात्मने गन्धं परिकल्पयामि आकाश तत्त्वात्मने पुष्पं समर्पयामि यं वायु तत्त्वात्मने धूपं परिकल्पयामि धूपमाघ्रापयामि धूपमाघ्रापयामि